ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। नारायणीयं दशकं 6 श्लोका 9। संसारचक्रं संसारचक्रं संसारचक्रम् अयि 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 संसारचक्रमयि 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 चक्रधर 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 क्रियाः ते क्रियाः ते क्रियाः ते क्रियास्ते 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 संसारचक्रमयि चक्रधर क्रियास्ते संसारचक्रमयि चक्रधर क्रियास्ते संसारचक्रमयि चक्रधर क्रियास्ते। वीर्यं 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 महा असुरगणः महा असुरगणः महा असुरगणः महासुरगणः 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 अस्ति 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 महासुरगुणः अस्ति महासुरगुणः अस्ति महासुरगुणः अस्ति महासुरगुणोऽस्ति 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 वीर्यं महासुरगुणोऽस्ति वीर्यं महासुरगुणोऽस्ति वीर्यं महासुरगुणोऽस्ति कुलानि शैलाः कुलानि शैलाः कुलानि शैलाः वीर्यं महासुरगुणोऽस्ति कुलानि शैलाः वीर्यं महासुरगुणोऽस्ति कुलानि शैलाः वीर्यं महासुरगुणोऽस्ति कुलानि शैलाः संसारचक्रमयि चक्रधर क्रियास्ते संसारचक्रमयि चक्रधर क्रियास्ते संसारचक्रमयि चक्रधर क्रियास्ते वीर्यं महासुरगुणोऽस्ति कुलानि शैलाः वीर्यं महासुरगुणोऽस्ति कुलानि शैलाः वीर्यं महासुरगुणोऽस्ति कुलानि शैलाः वीर्यं महासुरगुणोऽस्ति कुलानि शैलाः संसारचक्रमयि चक्रधर क्रियास्ते वीर्यं महासुरगुणोऽस्ति कुलानि शैलाः संसारचक्रमयि चक्रधर क्रियास्ते वीर्यं महासुरगुणोऽस्ति कुलानि शैलाः संसारचक्रमयि चक्रधर क्रियास्ते वीर्यं महासुरगुणोऽस्ति कुलानि शैलाः नाड्यः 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 सरित् समुदयः सरित् समुदयः सरित् समुदयः नाड्यसरित् समुदयः नाड्यसरित् समुदयः नाड्यसरित् समुदयः तरवः च रोम तरवः च रोम तरवः च रोम तरवश्च रोम तरवश्च रोम तरवश्च रोम नाड्यसरित् समुदयः नाड्यसरित् समुदयः नाड्यसरित् समुदयः तरवश्च रोम तरवश्च रोम तरवश्च रोम नाड्यसरित् समुदयः तरवश्च रोम नाड्यसरित् समुदयः तरवश्च रोम नाड्यसरित् समुदयः तरवश्च रोम जियात् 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 इदं वपुः इदं वपुः इदं वपुः जियादिदं वपुः जियादिदं वपुः जियादिदं वपुः अनिर्वचनीयम् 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 जियादिदं वपुरनिर्वचनीयम् जियादिदं वपुरनिर्वचनीयम् जियादिदं वपुरनिर्वचनीयम् ईश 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 जियादिदं वपुरनिर्वचनीयमीश जियादिदं वपुरनिर्वचनीयमीश जियादिदं वपुरनिर्वचनीयमीश नाड्यसरित् समुदय तरवश्च रोम
जीयादिदं वपुरनिर्वचनीयमीश नाड्यः सरित्समुदयस्तरवश्च रोम जीयादिदं वपुरनिर्वचनीयमीश नाड्यः सरित्समुदयस्तरवश्च रोम जीयादिदं वपुरनिर्वचनीयमीश संसारचक्रमयि चक्रधरक्रियास्ते वीर्यं महासुरगुणोऽस्थिकुलानि शैलाः संसारचक्रमयि चक्रधरक्रियास्ते वीर्यं महासुरगुणोऽस्थिकुलानि शैलाः संसारचक्रमयि चक्रधरक्रियास्ते वीर्यं महासुरगुणोऽस्थिकुलानि शैलाः नाड्यः सरित्समुदयस्तरवश्च रोम जीयादिदं वपुरनिर्वचनीयमीश नाड्यः सरित्समुदयस्तरवश्च रोम जीयादिदं वपुरनिर्वचनीयमीश नाड्यः सरित्समुदयस्तरवश्च रोम जीयादिदं वपुरनिर्वचनीयमीश संसारचक्रमयि चक्रधरक्रियास्ते वीर्यं महासुरगुणोऽस्थिकुलानि शैलाः नाड्यः सरित्समुदयस्तरवश्च रोम जीयादिदं वपुरनिर्वचनीयमीश संसारचक्रमयि चक्रधरक्रियास्ते वीर्यं महासुरगुणोऽस्थिकुलानि शैलाः नाड्यः सरित्समुदयस्तरवश्च रोम जीयादिदं वपुरनिर्वचनीयमीश संसारचक्रमयि चक्रधरक्रियास्ते वीर्यं महासुरगुणोऽस्थिकुलानि शैलाः नाड्यः सरित्समुदयस्तरवश्च रोम जीयादिदं वपुरनिर्वचनीयमीश संसारचक्रमयि चक्रधरक्रियास्ते वीर्यं महासुरगुणोऽस्थिकुलानि शैलाः नाड्यः सरित्समुदयस्तरवश्च रोम जीयादिदं वपुरनिर्वचनीयमीश संसारचक्रमयि चक्रधरक्रियास्ते वीर्यं महासुरगुणोऽस्थिकुलानि शैलाः नाड्यः सरित्समुदयस्तरवश्च रोम जीयादिदं वपुरनिर्वचनीयमीश संसारचक्रमयि चक्रधरक्रियास्ते वीर्यं महासुरगुणोऽस्थिकुलानि शैलाः नाड्यः सरित्समुदयस्तरवश्च रोम जीयादिदं वपुरनिर्वचनीयमीश